भेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। एकतरस्य अध्यासाङ्गीकारे अन्यतरस्य अभानप्रसङ्गात् अध्यस्तस्यैव भ्रमे भाननियमात् इमे रङ्गरजते इति समूहालम्बनवत् अवश्यम् इतरेतराध्यासः। अयं भागः मया पूर्वस्मिन् पाठे व्याख्यातः, तथापि तत्र किञ्चित् शोधनमपेक्षितमिति मन्ये। तस्मात् भूयोपि इममेव भागं किञ्चित् व्याख्यास्ये। इममेव भागम् अधिकृत्य किञ्चित् वदामि। एकतरस्य अध्यासाङ्गीकारे अन्यतरस्य अभानप्रसङ्गात् अत्र काचन आशंका समाधीयते। आशंका कीदृशी इति चेत् सिद्धान्तिना आत्मानात्मनोः इतरेतराध्यासः अङ्गीक्रियते। तदा पूर्वपक्षी एवं चोदयेत्, आत्मानात्मनोः इतरेतराध्यासः कुतः स्वीकार्यः? एकतराध्यासेनैव अस्माकं प्रतीतिः उपपादयितुं शक्यते। आत्मनि अनात्माध्यासे स्वीकृते अस्माकं प्रतीतिः उपपादयितुं शक्यते। अहं मनुष्यः इत्यादि या प्रतीतिर्वर्तते, तादृशी प्रतीतिः उपपादयितुं शक्यते। एवं चेत् कुतः सिद्धान्तिना आत्मानात्मनोः इतरेतराध्यासः स्वीक्रियते इति आशंका। तस्य समाधानं सिद्धान्तिना एवमुच्यते। यदि एकतराध्यासः एव स्वीक्रियते, नाम आत्मनि अनात्माध्यासः एव स्वीक्रियते, तर्हि अहं मनुष्यः इत्यादौ अध्यासे आत्मनः भानं न स्यात्। अहं मनुष्यः इति या प्रतीतिर्वर्तते, इयं प्रतीतिः अध्यासः, भ्रमः। यदि आत्मनि अनात्मनः एव अध्यासो भवति न वैपरीत्येन, तर्हि
अहं मनुष्यः इति भ्रमे आत्मनः भानमेव न स्यात्। तस्मात् तत्र तस्यां प्रतीतौ आत्मनः भानोपपादनार्थम् इतरेतराध्यासः वक्तव्यो भवति इति समाधानम्। एवमुक्ते सति कश्चन प्रष्टुमर्हति, यदि आत्मनः अनात्मनि अध्यासो नास्ति तर्हि अध्यासे आत्मनः भानं कुतो न स्यात्। एवं पृष्टे सति सिद्धान्ती वदति अध्यस्तस्यैव भ्रमे भाननियमात्। भ्रमे यद् भासते तत्सर्वम् अध्यस्तमेव इति कश्चन नियमः अस्ति। यथा इदं रजतम् इदं रजतम् इति अध्यासः अस्ति। शुक्तौ रजताध्यासः, तदा अयं भ्रमो भवति इदं रजतम् इति। अस्मिन् भ्रमे किं किं भासते? इदम् इति कश्चन प्रकारः भासते। इदन्ता भासते, रजतत्वम् अपि भासते। इदं रजतम् इति तस्य अध्यासस्य अंशद्वयं वर्तते। नाम इदं रजतम् इति अध्यासे अंशद्वयं भासते। तत्र यदि केवलस्य रजतस्य अध्यासः भवति तर्हि इदमंशस्य भानं न स्यात्। तस्मात् इदं रजतम् इति अध्यासे इदमंशस्य भानोपपादनार्थं तत्र रजते इदमंशस्यापि अध्यासः अस्माभिः अङ्गीक्रियते। आदौ रज्जौ न रज्जौ शुक्तौ रजताध्यासः, ततः परं रजतस्य शुक्तेः इदमंशस्य रजते अध्यासः। एवं अन्योन्याध्यासः अस्माभिरङ्गीक्रियते। तत् कुतः इति चेत् अध्यासे यद्यद् भासते, यो यो अंशः अध्यासे भासते तत्सर्वम् अध्यस्तमेव भवेत् इति नियमः अस्ति। इदानीम् अयं नियमः सिद्धान्तिना उपपाद्यते। भ्रमे अध्यस्तस्य एव भानम् इति नियमः कुतः स्वीकार्यः? तत्र का युक्तिः इति चेत् सिद्धान्ती तं नियमम् उपपादयति। तस्य नियमस्य उपपादनार्थं सिद्धान्तिना कश्चन दृष्टान्तः अवलम्ब्यते। समूहालम्बनभ्रमः। अत्र पूर्वपक्षी एवं चोदयितुं शक्यते। इदं रजतम् इति भ्रमे
केवलस्य रजतस्य एव अध्यस्तत्वेन प्रतीतिः भवतु, तत्र इदमंशस्य अध्यासः कुतः अपेक्षते? नाम इदमंशस्तु अग्रे एव अस्ति, अस्माकम् इन्द्रियगोचरे एव इदमंशो वर्तते। तस्य अध्यासः कुतः अपेक्षते इति पूर्वपक्षी चोदयितुं शक्नोति। नाम इदं रजतम् इति अध्यासे रजतं तु पुरतः नास्ति, यस्माद् रजतं पुरतो नास्ति तस्मात् रजतस्य अध्यासः अवश्यं वक्तव्यो भवति। किन्तु तत्र यः इदमंशो भासते सः इदमंशस्तु पुरतः अस्त्येव, इन्द्रियसन्निकृष्टो वर्तते। तस्मात् तस्य अध्यासः कुतः स्वीक्रियते इति पूर्वपक्षी चोदयितुं शक्नोति। तस्य समाधानमित्थं यः समूहालम्बनभ्रमः वर्तते तत्र उभावपि विषयौ इन्द्रियगोचरे एव स्तः। यथा इमे रङ्गरजते इति समूहालम्बनभ्रमः, तत्र अस्मिन् भ्रमे विषयद्वयं वर्तते। भ्रमः एकः एव, ज्ञानम् एकमेव, किन्तु तस्मिन् ज्ञाने वैपरीत्येन विषयद्वयं भासते। एवं सति द्वावपि विषयौ पुरतः तिष्ठतः अस्मिन् भ्रमे रङ्गः अपि पुरतो वर्तते, रजतम् अपि पुरतः वर्तते, किन्तु अस्माभिः रङ्गरजते वैपरीत्येन गृह्येते। नाम रङ्गे रजतबुद्धिर्भवति, रजते रङ्गबुद्धिर्भवति। एवं स्थिते यद्यपि उभे रङ्गरजते पुरतः एव स्तः, तथापि तयोः अध्यासः, तयोः अन्योन्याध्यासः अपेक्षितो भवति। अन्यथा इदं ज्ञानं समूहालम्बनभ्रमः भवितुं नार्हति। यद्यपि उभौ अपि विषयौ अग्रे स्तः, तथापि उभयोः अध्यासं विना तत्र समूहालम्बनभ्रमत्वं न स्यात्। नाम तस्मिन् भ्रमे, समूहालम्बनभ्रमे यद्यद्भासते तत्तद् अध्यस्तमेव। यद्यपि तत् अस्माकं सम्मुखे वर्तते तथापि तदध्यस्तमेव इत्यस्माभिरङ्गीकार्यं भवति। तथैव अन्यत्रापि अध्यासे यद्यपि कश्चन विषयः पुरतः एव स्यात्, इन्द्रियगोचरे एव स्यात्, तथापि यदा सः विषयः कस्मिंश्चित् भ्रमे भासते तदा सः अध्यस्तः इत्येव अङ्गीकार्यो भवति।
तस्मात् अध्यस्तस्यैव भ्रमे भानम् इति नियमः उपपादितो भवति। अत्र अनुमानम् एव मूह्यम्। भ्रमे भासमानम् अध्यस्तम्। भ्रमे भासमानम् इति पक्षः, अध्यस्तम् इति साध्यम्। तत्र हेतुः भ्रमविषयत्वात्, भ्रमज्ञानविषयत्वात् इति हेतुः। दृष्टान्तः समूहालम्बनभ्रमविषयवत् इति दृष्टान्तः। अनेन अनुमानेन अयं नियमः सिद्धो भवति। अध्यस्तमेव भ्रमेषु परिस्फुरति इति संक्षेपशारीरकोक्तः नियमः अनेन अनुमानेन सिद्ध्यति। तस्मात् अवश्यम् इतरेतराध्यासः आत्मानात्मनोः अपि इतरेतराध्यासः अङ्गीकार्यः भवति। यस्मादयं नियमः वर्तते तस्मात् आत्मानात्मनोरितरेतराध्यासः अङ्गीकार्यः, न तु एकतराध्यासः। सर्वबाधावधिभूत परिशेषेण च न शून्यवादापत्तिः। इदानीं पूर्वपक्षी पृच्छेत्, यदि आत्मानात्मानौ उभौ अपि अध्यस्तौ तर्हि उभयोरपि बाधो भवति। यद्यदध्यस्तं तत्तद्बाधितं भवति ज्ञानेन। सम्यग्ज्ञानेन अध्यस्तं बाधितं भवति। एवं सति यदा सम्यग्ज्ञानमुदेति तदा आत्मानात्मानौ उभौ अपि बाधितौ भवतः। सिद्धान्तिना आत्मानात्मनोः अन्योन्याध्यासः स्वीक्रियते। यदि अन्योन्याध्यासः स्वीक्रियते चेत् आत्मानात्मानौ उभौ अपि बाधितौ भवतः। यदि उभौ बाधितौ तर्हि तत्र किम् अवशिष्यते? किञ्चिन्नावशिष्येत। एवं सति शून्यवादप्रसङ्गः। आत्मा बाधितः अनात्मा अपि बाधितः इति चेत् शून्यवादप्रसङ्गः स्यात् इति पूर्वपक्षी शून्यवादप्रसक्तिम् आशङ्कते। तस्य समाधानं, यद्यपि आत्मानात्मनोः इतरेतराध्यासो भवति तथापि आत्मा स्वरूपतो नाध्यस्तः। आत्मनः स्वरूपं न अध्यस्तम्। अनात्मनस्तु स्वरूपमेवाध्यस्तं, किन्तु आत्मनः स्वरूपम् अध्यस्तं न भवति। सर्वस्यापि अध्यासस्य अधिष्ठानरूपेण आत्मनः स्वरूपम् अनध्यस्तं तिष्ठति। तर्हि आत्मनः अनात्मनि यः अध्यासः
अस्माभिरुच्य उच्यते सः कीदृशः इति चेत् सः संसर्गाध्यासः न तु स्वरूपाध्यासः। अनात्मनः आत्मनि स्वरूपाध्यासो भवति, किन्तु आत्मनः अनात्मनियो अध्यासः भवति, सः संसर्गाध्यासः। आत्मनः संसर्गः एव अनात्मनि अध्यस्यते, न तु स्वरूपेण। तस्मात् सम्यग्ज्ञानेन यदा अध्यस्तं सर्वं बाध्यते तदा सर्वबाधावधिभूतचैतन्यं तत्र अवशिष्यते। सर्वबाधावधिभूतचैतन्यपरिशेषेण अध्यासस्य अधिष्ठानम् अधिष्ठानभूतं चैतन्यं सर्वबाधायाः अवधिः भवति। अवधि नाम यत् परिशिष्यते, यद् अवशिष्यते तदेव अवधिरित्युच्यते। ततः परं बाधो न भवितुमर्हति। सर्वबाधावधिभूत चैतन्यपरिशेषेण न शून्यवादापत्तिः। अध्यासस्य अधिष्ठानभूतं चैतन्यं परिशिष्यते इति शून्यवादापत्तिर्नास्ति। सत्यानृतसंभेदावभासत्वात् अध्यासस्य। अध्यासो नाम सत्यानृतसंभेदः। सत्यानृतयोः परस्परतादात्म्यम् एव सत्यानृतसंभेदः इत्युच्यते। नाम सत्यानृतयोः परस्परं तादात्म्यं। तत्र यद् अनृतं भवति तद् अधिष्ठानज्ञानेन बाध्यते, सम्यग्ज्ञानेन बाध्यते, किन्तु यत् सत्यभूतं वस्तु तस्य बाधो न भवति। तस्मात् शून्यवादापत्तिर्नास्ति। तस्मात् पूर्वपूर्वाध्यासमूल एव अयम् उत्तरोत्तरः अहङ्काराद्यध्यासः इति पाठः स्यात् खलु। पाठः कथमस्ति? अहङ्काराध्यासः इति वा अहङ्काराद्यध्यासः इति वा? हाँ, अहङ्काराद्यध्यासः इति पाठः साधु। तस्मात् पूर्वपूर्वाध्यासमूल एवायम् उत्तरोत्तरः अहङ्काराद्यध्यासः। तस्मात् एवम् अध्यासः आत्मानात्मनोः इतरेतराध्यासः उपपादितो भवति। तस्मात् पूर्वपूर्वाध्यासमूलः एव अयम् उत्तरोत्तरः अहङ्काराद्यध्यासः। प्रथमं अस्माभिः अध्यासस्य क्रमः पूर्वमेव दृष्टो वर्तते। आदौ अज्ञानस्य आत्मनि अध्यासो भवति। आत्म अज्ञानयोः इतरेतराध्यासः। अयम् अध्यासः पूर्वं भवति, आदौ भवति। ततः परम् अज्ञानविशिष्टे आत्मनि अहङ्काराध्यासः। एवं सति अहङ्काराध्यासात् पूर्वं
अज्ञानाध्यासो भवति। तस्मादुत्तरम् अहङ्काराध्यासो भवति। एवं सति यः पूर्वाध्यासः भवति तन्मूलकः एव उत्तराध्यासो भवति। तस्मात् पूर्वपूर्वाध्यासमूलः एव अयम् उत्तरोत्तरः अहङ्काराद्यध्यासः। प्रथमम् एकः अध्यासो भवति, ततः परम् अन्यस्य बहिर्भूतस्य अध्यासो भवति। एवम् अध्यासस्य क्रमः अस्माभिर्दृष्टः। अयम् अध्यासः बीजाङ्कुरवत् अनादिः। अत्र अज्ञानस्य यः अध्यासो भवति सः कारणाध्यासः इत्युच्यते। शुद्धे आत्मनि अज्ञानस्य अध्यासः कारणाध्यासः। अज्ञानस्य अध्यासस्तु अनादिः। तस्य उत्पत्तिर्वा नाशो वा न भवति, तत्तु अनादिः। यावत् ब्रह्मज्ञानं तिष्ठति, ब्रह्मज्ञानपर्यन्तं तिष्ठति, तस्मात् पूर्वं तस्य लयो न भवति, अज्ञानस्य लयो न भवति। किन्तु अज्ञानादुत्तरं यद्यदध्यस्यते, यथा अहङ्कारः, इन्द्रियाणि, एते अध्यासाः सुषुप्तौ वा प्रलये वा लीयन्ते। सुषुप्तौ अस्माभिः किम् अनुभूयते? अहङ्काराध्यासः नानुभूयते। अहङ्कार इन्द्रियादीनाम् अध्यासः अस्माभिर्नानुभूयते। किन्तु जाग्रति प्रबोधसमये भूयोऽपि एते अध्यासाः अनुभूयन्ते। नाम अहङ्कारादीनाम् अध्यासस्य उत्पत्तिः लयः च दृश्यते, अनुभूयते। तथापि एकस्य अध्यासस्य कृते संस्कारः अपेक्षितो भवति। संस्कारः अपि अध्याससामग्र्याम् अन्तर्भवति। यथा यदि रज्जौ सर्पाध्यासः भवति चेत् कस्य सर्पाध्यासो भवितुमर्हति? येन पूर्वं कश्चन सर्पः दृष्टः सः एव तस्यैव सर्पाध्यासो भवितुमर्हति। केनचित् पूर्वं सर्पः न दृष्टः एव इति चेत् सः रज्जौ सर्पं द्रष्टुं न शक्नोति। इत्युक्ते अध्यासार्थं संस्कारः अपेक्षितो भवति। येन पूर्वं कुत्रचित् सर्पो दृष्टः तस्य सर्पस्य संस्कारः वर्तते तस्य मनसि। पूर्वं सर्पानुभवेन उत्पन्नः संस्कारः तस्य मनसि वर्तते। तस्मादेव सः रज्जौ सर्पं द्रष्टुं शक्नोति। नाम संस्कारः अध्याससामग्र्याम् अन्तर्भूतो वर्तते।
तथैव अत्रापि यदा प्रबोधसमये अस्माभिः अहङ्कारादीनाम् अध्यासः अनुभूयते इत्युक्ते अहङ्कारादीनां नूतनतया अध्यासो भवति प्रबोधसमये वा सृष्टिसमये वा। एवं सति तदर्थम् अध्यासस्य अहङ्कारादीनां तादात्म्यस्य संस्कारः अपेक्षितो भवति। यदि मम अहङ्कारेण तादात्म्यम् अनुभूयते तत्तादात्म्यम् अध्यासः इति चेत् तदर्थम् अहङ्कारतादात्म्यस्य संस्कारः अपेक्षितः। यथा सर्पभ्रमः सर्पस्य संस्कारमपेक्षते तथैव अहङ्कारादीनाम् अध्यासः अपि अहङ्कारादीनां संस्कारमपेक्षते। सः संस्कारः कुतो जायते इति चेत् ह्यः यः अध्यासः मया अनुभूतः नाम सुषुप्तेः पूर्वं यः अहङ्कारः मया अनुभूतः तस्य संस्कारः मयि तिष्ठति। सः पूर्वम् अनुभूतः अध्यासः तस्य संस्कारः उत्तराध्यासस्य कारणं भवति। एवं पूर्वपूर्वः अध्यासः उत्तरोत्तराध्यासस्य कारणं भवति। ह्यः मया अहङ्कारादीनाम् अध्यासः अनुभूतः तस्य संस्कारः तिष्ठति। तत्संस्कारवशात् अद्य प्रातः प्रबोधसमये भूयोपि अहङ्काराध्यासः नाम अन्यः अहङ्काराध्यासः अद्य भवति। एवं पूर्वपूर्वः अध्यासः उत्तरोत्तराध्यासस्य हेतुर्भवति। संस्कारद्वारा हेतुर्भवति। एवं अहङ्काराध्यासः बीजाङ्कुरवत् अनादिः। अत्र पूर्वपूर्वाध्यासमूलः एव उत्तरोत्तराध्यासः इत्युक्ते अस्माभिः पूर्वदृष्टो यः क्रमः सः न अपेक्षते। अत्र ह्यः यः अध्यासः अभूत् सः अद्यतनाध्यासस्य हेतुर्भवति। एवम् अत्र पूर्वपूर्वाध्यासः इत्यनेन अज्ञानाध्यासः अहङ्काराध्यासः एवं न स्वीकार्यः। यः पूर्वम् अनुभूतः अहङ्काराध्यासः सः अद्य अनुभूयमानस्य अहङ्काराध्यासः हेतुर्भवति। अद्य यः अहङ्काराध्यासः अनुभूयते सः श्वः अनुभूयमानस्य अहङ्काराध्यासस्य हेतुर्भवति। एवम् अध्यासः बीजाङ्कुरवत् अनादिर्भवति इत्याशयः। एवं यः अज्ञानस्य अध्यासो भवति सः कारणाध्यासः। अन्येषाम् अध्यासानां कारणभूतः अध्यासः अज्ञानाध्यासः। अज्ञानाध्यासे एवं क्रमः नास्ति।
तत्र बीजाङ्कुरवत् पूर्वपूर्वाध्यासस्य उत्तरोत्तराध्यासं प्रति कारणत्वम् इति न वक्तव्यं। कारणाध्यासविषये तत्र तु एकः एव अध्यासः, सः अनादिः। तदेव उच्यते अविद्याध्यासश्च एकः एव अनादिः। कारणाध्यासभूतः अविद्याध्यासः सः एकः एव। तत्र तस्य अध्यासस्य उत्पत्तिर्वा लयो वा नानुभूयते। एकः एव अनादिः। किन्तु अन्ये अध्यासाः नाम अहङ्कारादि अध्यासाः, तस्मादेवात्र अहङ्काराद्यध्यासः इत्युक्तः, न तु अज्ञानाद्यध्यासः इति। अहङ्काराद्यध्यासः तस्य सृष्टिः उत्पत्तिः लयः अस्माभिरनुभूयते। इत्युक्ते तत्र अध्यासानां परम्परा भवति बीजाङ्कुरवत्। एकः अहङ्काराध्यासः, तस्य लयः, ततः परं तस्य तत्संस्कारवशात् भूयोपि अहङ्काराध्यासः एवं प्रवर्तते। इदानीम् अध्यासभाष्यम् अधिकृत्य कश्चन प्रश्नः। तत्र भाष्यकारैः अध्यासभाष्ये अध्यासस्य लक्षणं किमुक्तम् इति चेत् स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति अध्यासस्य लक्षणम्। स्मृतिरूपः परत्र पूर्वदृष्टावभासः। तत्र स्मृतिरूपः इत्यनेन इत्यस्य कोऽर्थः इति चेत् स्मर्यमाणसदृशः इति। अत्र किञ्चित् वक्तव्यं भवति। अध्यासविषये यदा चिन्तयामः तदा तत्र अर्थाध्यासः ज्ञानाध्यासः इति भेदो वर्तते। अर्थाध्यासो नाम किम्? अध्यासे यो विषयः भाति, नाम यः अध्यस्तः विषयः, सः अर्थाध्यासः इत्युच्यते। यदा अर्थाध्यासः इति वदामः तदा अध्यासः इत्यस्य व्युत्पत्तिः कर्मव्युत्पत्तिः। अध्यस्यते इति अध्यासः इति कर्मव्युत्पत्तिः। नाम यद् अध्यस्तं वस्तु, यथा अयं सर्पः इति ज्ञाने दृश्यमानः सर्पः अर्थाध्यासः। अपि च तत्र सर्पस्य यत् ज्ञानं वर्तते तज्ज्ञानं ज्ञानाध्यासः इत्युच्यते। यदा अयं सर्पः इति अध्यासो भवति तदा तत्र किं किं भवति इति चेत् तत्र अध्यस्तः सर्पः अस्ति। न केवलम् अध्यस्तः सर्पः, अध्यस्तस्य सर्पस्य ज्ञानम् अपि वर्तते। इदं ज्ञानं ज्ञानाध्यासः इत्युच्यते। यदा ज्ञानाध्यासः इति वदामः
तदा तत्र अध्यासः इति शब्दस्य व्युत्पत्तिः अध्यसनम् अध्यासः इति भावव्युत्पत्तिः। अध्यसनम् अध्यासः इति भावव्युत्पत्तिः। यदा भावव्युत्पत्तिः तदा ज्ञानाध्यासः, यदा कर्मव्युत्पत्तिः तदा अर्थाध्यासः। अत्र स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति भाष्ये अध्यासस्य लक्षणं वर्तते। तस्य व्याख्यानं दृश्यते चेत् इदमेव लक्षणम् अर्थाध्यासे अपि योज्यते, ज्ञानाध्यासे अपि योज्यते। यदि इदं लक्षणम् अर्थाध्यासविषये योज्यते चेत् तदा स्मृतिरूपः इत्यस्य कः अर्थः भवति चेत् स्मृतिसदृशः इति अर्थो भवति। नाम ज्ञानाध्यासो यः ज्ञानाध्यासः सः स्मृतिसदृशः भवेत्, नाम स्मृतिज्ञानसदृशो भवति इति। तत्र सादृश्यं कीदृशं सादृश्यम् इति चेत् संस्कारजन्यत्वं सादृश्यं। यथा स्मृतौ संस्कारः हेतुर्भवति तथैव अध्यासे अपि ज्ञानाध्यासे अपि संस्कारः हेतुर्भवति इति स्मृतेः अध्यासज्ञानस्य च सादृश्यं वर्तते। किन्तु यदा इममेव लक्षणम् अर्थाध्यासे योजयामः तदा स्मृतिरूपः इत्यस्य कोऽर्थः इति चेत् स्मर्यमाणसदृशः इति। यः स्मर्यमाणः विषयः तत्सदृशः अर्थाध्यासः। नाम यः स्मर्यमाणः विषयः सः कथं स्मर्यते इति चेत् संस्कारवशात् स्मर्यते। स्मर्यमाणविषयस्य संस्कारः अस्माकम् अन्तःकरणे वर्तते चेदेव अस्माभिः सः स्मर्तुं शक्यते। तथैव यः अध्यस्यमानः विषयः सः कथम् अध्यस्यते चेत् तस्यापि पूर्वं संस्कारः स्यात्। तस्य संस्कारे सत्त्वे एव सः विषयः अध्यस्तुं शक्यते। स्मृतिरूपः परत्र नाम यः अध्यस्यमानः विषयः यत्र अध्यस्यमानविषयः नास्ति तत्र, नाम अध्यस्यमानविषय अभाववति प्रदेशे। यथा रज्जौ सर्पाध्यासः क्रियते चेत् तत्र वस्तुतः सर्पः नास्ति, नाम सर्प अभाववति रज्जौ सर्पः अध्यस्यते। परत्र नाम अध्यस्यमानवस्तु अभाववति अधिकरणे अधिष्ठाने। पूर्वदृष्टावभासः पूर्वदृष्ट अवभासः। पूर्वदृष्टस्य नाम पूर्वदृष्टसदृशस्य अवभासः।
पूर्वदृष्टजातीयस्य अवभासः इत्यर्थः। नाम यदा सर्पस्य अवभासो भवति तदा सः सर्पः पूर्वदृष्टजातीयः स्यात्। पूर्वं तादृशः सर्पः अनुभूतः, तत्सदृशः तज्जातीयः अन्यः सर्पः अत्र अवभासते। आध्यासिकः सर्पः अत्र अवभासते इति अध्यासस्य लक्षणम्। अत्र अवभासः इत्यत्रापि द्वेधा व्युत्पत्तिः करणीया भवति। यदि अर्थाध्यासः स्वीक्रियते तर्हि अवभासते इत्यवभासः। अवभासते इत्यवभासः नाम यः भासते, भासमानः विषयः अवभासः इत्युच्यते। किन्तु यदा ज्ञानाध्यासः उच्यते तदा अवभासनम् अवभासः इति कर्मव्युत्पत्तिः। परत्र इदानीं पूर्वपक्षं पठामः। ननु अध्यासस्य अनादित्वे स्मृतिरूपः परत्र पूर्वदृष्टावभासः अध्यासः इति वदता भाष्यकारेण स्मृतिरूपत्वेन संस्कारजन्यत्वमुक्तं विरुध्येतेति चेत्। इदानीम् आदौ पूर्वपक्षः सम्यक् अवगन्तव्यः। पूर्वपक्षी किं वदति इति चेत् यदा किञ्चित् लक्षणं क्रियते तदा तत्र अव्याप्त्यादिदोषाः निवारणीयाः भवन्ति। यदि कस्मिंश्चित् लक्षणे अव्याप्तिर्वा अतिव्याप्तिर्वा असम्भवो वा भवति तर्हि तल्लक्षणं दुष्टलक्षणम् इत्युच्यते। तत्र दोषो भवति। किन्तु यस्मिन् लक्षणे अव्याप्त्यादयो दोषाः न सन्ति तादृशं लक्षणमेव समीचीनं लक्षणम्। एवं सति अत्र भाष्यकारेण यः अध्यासस्य लक्षणः अभिहितः तस्मिन् कश्चन घटको वर्तते स्मृतिरूपः इति। स्मृतिरूपः इति नाम स्मर्यमाणसदृशः वा स्मृतिसदृशः वा इति तस्यार्थः। नाम अध्यासः संस्कारजन्यः स्यात् इत्याशयः। संस्कारजन्यत्वम् अध्यासस्य लक्षणे संस्कारजन्यत्वम् अंतर्भूतो वर्तते। किन्तु इदानीं सिद्धान्तिना किमुक्तं? यः अज्ञानस्य अध्यासः नाम कारणाध्यासः सः एकः एव अनादिः इति। यदि कारणाध्यासः एकः अनादिश्च तर्हि तत्र संस्कारजन्यत्वं न स्यात्। कारणाध्यासे संस्कारजन्यत्वं नास्ति इति पूर्वं सिद्धान्तिना सूचितम्। यदि कारणाध्यासे संस्कारजन्यत्वं नास्ति तर्हि किं भवति इति चेत् यः भाष्यकारोक्तः यद्भाष्यकारोक्तम् अध्यासस्य लक्षणं तस्य
कारणाध्यासे अव्याप्तिः स्यात्। नाम कारणाध्यासे अध्यासस्य इदं लक्षणं नास्ति। कुतः? तत्र स्मृतिरूपत्वं नास्ति, संस्कारजन्यत्वं नास्ति। यद् अनादि भवेत् तत्र संस्कारजन्यत्वं कथं भवितुमर्हति? अनादिः इत्युक्ते तत्र जन्यत्वमेव नास्ति। यदि जन्यत्वमेव नास्ति तर्हि संस्कारजन्यत्वं कथमुच्येत? तस्मात् अध्यासलक्षणस्य अव्याप्तिः, तत्र अव्याप्तिदोषः वर्तते इति पूर्वपक्षी चोदयति। ननु अध्यासस्य अनादित्वे यदि अध्यासः अनादिः तदा स्मृतिरूपः परत्र पूर्वदृष्टावभासः अध्यासः इति वदता भाष्यकारेण। एवं कः वदति? भाष्यकारः अध्यासभाष्ये वदति। स्मृतिरूपत्वेन संस्कारजन्यत्वम् उक्तम्, भाष्यकारेण स्मृतिरूपः इति पदेन अध्यासस्य संस्कारजन्यत्वम् अभिहितम्। इदं लक्षणं विरुध्येत। कुतः विरुध्येत इति चेत् कारणाध्यासे अव्याप्तिर्वर्तते इत्यतः विरुध्यते। इति चेत् एवं पूर्वपक्षः तस्य समाधानमुच्यते। न कार्याध्यासाभिप्रायत्वात् तस्य एवं नास्ति, तत्र अव्याप्तिर्नास्ति। कुतः अव्याप्तिर्नास्ति इति चेत् यः स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति यद् लक्षणमुच्यते तत् सर्वस्याप्यध्यासस्य लक्षणं न भवति। तत् केवलस्य कार्याध्यासस्य लक्षणं भवति, न तु कारणाध्यासस्य। एवमुच्यते चेत् तत्र अव्याप्तिदोषः परिहृतो भवति। न कार्याध्यासाभिप्रायत्वात् तस्य भाष्योक्तस्य लक्षणस्य कार्याध्यासाभिप्रायत्वात् नाम कार्याध्यासस्य लक्षणत्वात् तत्र अव्याप्तिदोषः नास्ति। एवं सति अध्याससामान्यस्य किं लक्षणम्? अध्याससामान्यं नाम तत्र कार्याध्यासः अपि अंतर्भवति, कारणाध्यासः अपि अंतर्भवति। नाम कार्यकारण उभयविधाध्यासस्य नाम अध्याससामान्यस्य लक्षणं किम्? नाम एकः तादृशः लक्षणो वक्तव्यः, तादृशं लक्षणं वक्तव्यं यद् उभयानुगतं भवति। उभयानुगतं नाम कार्याध्यासे अपि अनुगतं स्यात्, कारणाध्यासे अपि अनुगतं स्यात्, तादृशं लक्षणं वक्तव्यं भवति। तत् किं लक्षणमिति चेत् परत्र परावभासः इत्येतावन्मात्रस्यैव उभयानुगतस्य लक्षणत्वात्। परत्र परावभासः तत्र स्मृतिरूपः इत्येतत् त्यक्तव्यम्। पूर्वदृष्ट इत्यपि त्यक्तुं शक्यते।
परत्र अवभासः इत्येतावन्मात्रम् अध्यासस्य उभयानुगतं लक्षणं भवति। नाम उभयानुगतं लक्षणं भवति। इदं लक्षणं कार्याध्यासे अपि वर्तते, कारणाध्यासे अपि योजयितुं शक्यते। परत्र अवभासः, परत्र नाम यत्र अध्यस्यमानं वस्तु नास्ति, नाम अध्यस्यमानवस्तु अभाववति प्रदेशे अवभासः, तादृशस्य अवभासः। नाम रजताभाववति प्रदेशे रजतावभासः। परत्र परावभासः इत्येतावन्मात्रस्यैव उभयानुगतस्य लक्षणत्वात्। एतन्मात्रम् उभयानुगतं भवति, नाम कार्याध्यासे अपि अनुगतं भवति, कारणाध्यासे अपि अनुगतं भवति। तस्मादेतदेव अध्याससामान्यस्य लक्षणं भवति। नाम अध्यासस्य लक्षणं किम् इति पृष्टे सति किं वक्तव्यं? परत्र अवभासः इति। कार्याध्यासस्य लक्षणं किमिति पृष्टे सति स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति वक्तुं शक्यते। एवम् एकं समाधानम्। अग्रे अन्यत् समाधानं दीयते। अध्यासस्य नाम स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति तु कारणाध्यासमात्रस्य लक्षणं, न तु कार्याध्यासस्य इति स्पष्टं। तर्हि अध्याससामान्यस्य किञ्चित् अन्यल्लक्षणं नाम परत्र अवभासः इति तु भाष्यकारैः नोक्तं, तत्तु अस्माभिः तथोच्यते। अध्यासभाष्ये एव सर्वानुगतस्य नाम उभयानुगतस्य अध्यासस्य लक्षणम्, उभयानुगतम् अध्यासस्य लक्षणं किञ्चिदस्ति वा इति चेत् सिद्धान्ती वदति तादृशं लक्षणम् अन्यत्र अस्ति। नाम अध्यासभाष्ये एव वर्तते, किन्तु स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति न। तत्रैव अध्यासभाष्ये उभयानुगतम् अन्यल्लक्षणमपि अस्माभिर्दृश्यते। तत् किं? यद्वा सत्यानृते मिथुनीकृत्य इति भाष्यवचनात् सत्यमिथ्यावस्तु संभेदावभासः अध्यासः इत्येव सिद्धान्तलक्षणम्। यद्वा अन्यत् समाधानमुच्यते। कुतः अन्यत् समाधानमुच्यते इति चेत् पूर्वस्मिन् समाधाने काचिद् अरुचिः स्यात्। अरुचिः कथमिति चेत् परत्र परावभासः इति तु भाष्ये न दृश्यते, नाम तद् भाष्यकारवचनं नास्ति। अध्यासभाष्ये भाष्यकारैः अध्यासस्य अध्याससामान्यस्य लक्षणं नोक्तम् इति भवेत् किल। तदर्थं समाधानान्तरमुच्यते। यद्वा अध्यासभाष्ये एव अध्याससामान्यस्य लक्षणं कथमुक्तमिति चेत् सत्यानृते मिथुनीकृत्य इति भाष्ये एव अस्ति। इति भाष्यवचनात् एवं भाष्यवचनं वर्तते। तस्मात् सत्यमिथ्यावस्तु संभेदावभासः, सत्यमिथ्यावस्तुनोः संभेदः, संभेदः नाम तादात्म्यं। तादात्म्येन
सत्यमिथ्यावस्तुनोः अवभासः। अयमेव अध्यासः इत्येव सिद्धान्तलक्षणम्। इदमेव सिद्धान्तिना अभिप्रेतम् अध्यासस्य लक्षणम्। तेन कारणाध्यासे अपि न लक्षणाव्याप्तिः। यदि इदम् अध्यासस्य लक्षणमिति स्वीक्रियते तर्हि कारणाध्यासे लक्षणाव्याप्तिः न स्यात्। कारणाध्यासे अपि सत्यानृतयोः मिथुनीकरणं वर्तते, कार्याध्यासे अपि वर्तते इति कृत्वा इदं सर्वत्रानुगतम् इदम् उभयानुगतं कारणकार्योभयानुगतम् अध्यासस्य लक्षणं भवति इति तत्र अस्मिन् लक्षणे कोऽपि दोषो नास्ति इति समाधानम्। अध्यासलक्षणविषये चोद्यस्य समाधानम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।